शक्तिरन् विश्वङ्गः कृताप्रभाविषु नित्यं च समचित्तत्वं निशा निष्वपत्तिषु मयि चानन्ययोगेन भक्तिर्बन्विचारिणी विवित्तकेशसेवित्वम् अर्चिष्ट आध्यात्मज्ञानमित्युक्तम् तत्त्वज्ञानाप्रदर्शनम् एतद् ज्ञानमिति प्रोक्तम् अज्ञानं यदक्ष्यामि यत् ज्ञात्वा नृतमस्मृते अनादिमत्पदम् ब्रह्म न सत्ता न शक्तुश्चे सर्वतः प्राणिपादन्त सर्वतो शिशिरमुखं सर्वत्र सुखमलोके सर्वमानव्यतिष्ठति सर्वे प्रियाण्यासं सर्वे प्रियविभजितम् असक्तं सर्वपुच्छ

ड्नासका लामुच्चि भिन्यान दीयु धन्यान यामुण नियुन्यान आपकर्णा को बीती शगान आपर्णा यान आбы नहां को विन्यान

केचिदात्मानमात्मना अन्येषांख्येन योगेन कर्मयोगेन चापरे अन्ये वानन्तः श्रुत्वा नेभ्युपासते मृत्यं श्रुतिपरायणाः

सर्वत्रावृष्टिरोगे तथा कृष्णं लोकमिमन्त्रे क्षेत्रं क्षेत्रे तथा कृष्णं प्रकाश क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विना श्रीमद्भगवद्गीता सुष्ठद्यायां ये श्रीकृष्णार्जुनसम्भ्रामे क्षेत्रक्षेत्रज्ञान

सर्वता ज्ञानमावृत्य सुतमः प्रमादे सञ्चयच्युता